सर्वेभ्यो नमस्कारः। श्रीगुरुभ्यो नमः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इदानीं भाषापाकः द्वितीयः अस्य पुस्तकस्य अध्ययनं प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके आहत्य एकोत्तरं शतं 101 लेखाः सन्ति। वस्तुतस्तु अस्मिन् पुस्तके एते लेखाः क्रमेण एव स्थापिताः सन्ति। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके तेषां भिन्नेषु प्रकरणेषु वर्गीकरणं कृतम् आसीत्, परन्तु अस्मिन् पुस्तके तथा न दृश्यते। तथापि अस्माकम् अध्ययनसौलभ्यार्थम् एतेषां सर्वेषाम् अपि लेखानां मया 12 प्रकरणेषु विभाजनं कृतम् अस्ति। तद् अत्र स्क्रीन् मध्ये द्रष्टुं शक्यते। तत्र धातुप्रयोगः इति विषयम् अधिकृत्य 16 लेखाः सन्ति। कृदन्तप्रकरणम् इति विषयम् अधिकृत्य 14 लेखाः सन्ति। अनेनैव प्रकारेण प्रत्येकं विषयम् अधिकृत्य केचन लेखाः अस्मिन् पुस्तके स्थापिताः वर्तन्ते। अस्माकम् अध्ययनसौलभ्यार्थम् एतेषां विषयाणां क्रमेण अध्ययनं करिष्यामः। अतः अद्यतनवर्गे धातुप्रयोगः इति विषयम् अधिकृत्य अस्मिन् विषये अस्मिन् प्रकरणे विद्यमानानां 16 लेखानाम् अत्र अध्ययनं करिष्यते। अस्मिन् वर्गे तु प्रायेण 4-5 एव विषयानां लेखानाम् अध्ययनं भविष्यति। प्रायेण अत्र 3 वर्गाः आवश्यकाः, परन्तु धातुप्रयोगस्य विषये विद्यमानानां लेखानां क्रमेण अध्ययनं कृत्वा तदनन्तरं कृदन्तप्रकरणं, तदनन्तरं शब्दसाधुत्वचिन्तनम् इत्येतेषाम् अन्येषां विषयाणाम् अध्ययनं करिष्यामहे। धातुप्रयोगः। तत्र धातुप्रयोगः इत्यस्मिन् प्रकरणे विद्यमानानां लेखानाम् अध्ययनात् पूर्वं धातूनां विषये काचित् पीठिका अस्माभिः ज्ञेया। प्रायेण सर्वैः एते विषयाः पूर्वमेव ज्ञायन्ते एव, तथापि किञ्चित् सौलभ्यार्थम् एतेषां विवरणम् अहम् अत्र ददामि। तत्र धातवः संस्कृतव्याकरणे विद्यमानाः त्रिविधाः सन्ति। धातुपाठः इति यः धातूनां गणः, धातूनां सङ्कलनं विद्यते, भूसत्तायाम् एधवृद्धौ स्पर्धसङ्घर्षे इति प्रकारेण आहत्य 200 धातवः अस्मिन् धातुपाठे सन्ति। एते सर्वे धातवः प्रथमे गणे स्वीक्रियन्ते। एतेषाम् औपदेशिकधातवः इति नाम दत्तम् अस्ति। उपदेशः एतेषां धातुपाठे क्रियते, अतः एते औपदेशिकधातवः सन्ति। अयं धातुपाठः सूत्रपाठं यावत् पाणिनिना एव विरचितः इति पण्डितैः मन्यते। तत्र धातुपाठे विद्यमानाः अर्थाः तु केवलं केचन एव पाणिनिना स्थापिताः। प्रायेण बहूनां धातूनाम् अर्थाः अन्येन भीमसेनाचार्य इत्यनेन इति कश्चन वैयाकरणः आसीत्, तेन स्थापिताः सन्ति। अतः भूसत्तायाम् एध वृद्धौ इति ये सर्वे अर्थाः सन्ति ते भीमसेनाचार्यकृताः सन्ति इति पण्डितैः मन्यते। अतएव भट्टोजिदीक्षितेन शब्दकौस्तुभाख्ये ग्रन्थे भीमसेनादयः हि
अर्थं निदिर्दिशुः इति स्मर्यते इति वाक्यम् उक्तम् अस्ति। अत्र भीमसेनादयः इत्यनेन प्रामुख्येन भीमसेनः परन्तु केचन अन्ये अपि सन्ति इति निर्देशः भट्टोजीदीक्षितेन कृतः अस्ति। अयं तु धातूनां प्रथमः गणः। द्वितीयः गणः अस्ति सौत्राः धातवः। इत्युक्ते पाणिनिना यः सूत्रपाठः विरचितः अस्मिन् सूत्रपाठे अपि पाणिनिना केचन धातवः सूत्रेषु निबद्धाः सन्ति। यथा तृतीयाध्यायस्य प्रथमपादे इदं सूत्रं विद्यते स्तम्भुस्तुम्भुस्कम्भुस्कुम्भुस्कुञ्भ्यश्नुश्च। अस्मिन् सूत्रे पाणिनिना आहत्य पञ्चधातवः निर्दिष्टाः सन्ति। स्तम्भु, स्तुम्भु, स्कम्भु, स्कुम्भु तथा स्कुञ्। एतेभ्यः पञ्चभ्यः धातुभ्यः केवलम् अन्तिमः धातुः धातुपाठे अपि दृश्यते, परन्तु तत्र तस्मिन् सूत्रे विद्यमानाः आदिमाः चत्वारः धातवः धातुपाठे न सन्ति। केवलं सूत्रे तेषां निर्देशः कृतः अस्ति। एते सर्वे धातवः सौत्राः धातवः इति नाम्ना ज्ञायन्ते। अन्यदेकम् उदाहरणं ऋतेरियङ् इति तत्र तृतीयाध्याये प्रथमः पादे सूत्रं विद्यते। अस्मिन् सूत्रे विद्यमानः ऋत् इति धातुः अपि धातुपाठे न विद्यते। तत्र जालपुटं गच्छामः अष्टाध्यायी.com इत्यत्र, तत्र तु मया अयं धातुः स्थापितः अस्ति। तत्र अस्माकं सौलभ्यार्थम् अस्य धातोः स्थापनं कृत्वा अयं सौत्रः धातुः इति अपि तत्र लिखितमस्ति, परन्तु मूलरूपेण पाणिनीयधातुपाठे अयं धातुः न विद्यते। इदानीम् एतादृशः भेदः किमर्थः? किमर्थम् एते धातवः धातुपाठे न विद्यन्ते इत्यस्य प्रश्नस्य उत्तरं नास्ति। तत्र मूलधातुपाठे एते धातवः नैव आसन्, उत प्रायेण ते आसन् परन्तु कथञ्चित् तेषां त्यागः अभवत् इति कथञ्चित् तस्य समर्थनं पण्डितैः दीयते। अस्तु, अग्रे गच्छामः। तत्र धातूनां तृतीयः भेदः आतिदेशिकधातवः नो चेत् प्रत्ययान्ताः धातवः इति अस्ति। ये धातवः प्रातिपदिकात् आरभ्य कस्यचन प्रत्ययस्य योजनेन सिद्ध्यन्ति, नो चेत् ये धातवः कस्मात् धातोः आरभ्य कस्यचन प्रत्ययस्य योजनेन सिद्ध्यन्ति, ते धातवः आतिदेशिकधातवः नो चेत् प्रत्ययान्ताः धातवः इति नाम्ना ज्ञायन्ते। यथा श्येन इति प्रातिपदिकमस्ति, श्येनः इव आचरति। अस्मिन् सन्दर्भे श्येन इति प्रातिपदिकात् कश्चन क्यङ् इति प्रत्ययः क्रियते चेत् श्येनाय इति नूतनः धातुः सिद्ध्यति। अयं धातुः पाणिनेः धातुपाठे नास्ति, परन्तु अस्य धातोः अपि श्येनायते, श्येनायेते, श्येनायन्ते इत्येतानि रूपाणि अवश्यं भवितुम् अर्हन्ति। एवमेव सत्यम् आचष्टे इत्यत्र सत्यापयति इति णिच् इति प्रत्ययस्य योजनेन अन्यः धातुः सिद्ध्यति। अनेन प्रकारेण धातवः संस्कृतव्याकरणे त्रिविधाः सन्ति, तेषां त्रयः प्रकाराः विद्यन्ते। धातुपाठस्य विषये किञ्चित् उक्त्वा तदनन्तरं लेखानाम् अध्ययनं प्रारभामहे। तत्र पाणिनीयधातुपाठः इति एकः एव ग्रन्थः नास्ति, अपि तु तस्य बहूनि संस्करणानि, बहूनि पाठान्तराणि सन्ति। बहवः पण्डिताः तेषां तेषां समये, तेषां तेषां प्रदेशे विद्यमानानां धातूनां सङ्कलनं कृत्वा धातुपाठान् रचितवन्तः। तेषु एतेषु सर्वेषु धातुपाठेषु
मुख्याः सन्ति क्षीरस्वामी विरचितः क्षीरतरङ्गिणी इति धातुपाठः, मैत्रेयरक्षितेन विरचितः धातुप्रदीपः इति धातुपाठः। तत्र मैत्रेयरक्षित इति एकम् एव नाम विद्यते। The name of the person is Maitreya Rakshita. तेन कृतः धातुपाठः धातुप्रदीपः। सायणाचार्यः, यैः वेदानाम् अध्ययनं कृतं तेषां कृते इदं नाम परिचितं स्यात्। सायणाचार्येण कृतः धातुपाठः माधवीयधातुवृत्तिः इति। सिद्धान्तकौमुद्याम् अपि भट्टोजी दीक्षितैः धातुपाठः कश्चन स्थापितः अस्ति। अन्येऽपि बहवः वैयाकरणाः आसन्, तेषां भिन्नानि व्याकरणानि आसन्। तेषु व्याकरणेषु अपि बहवः धातुपाठाः विद्यन्ते। तेषाम् अपि अद्यतनकाले पण्डितैः अध्ययनं क्रियते। यथा काशकृत्स्न व्याकरणम् अस्ति, तस्य काशकृत्स्न धातुपाठः अस्ति। चान्द्र व्याकरणस्य कश्चन धातुपाठः अस्ति। जैनेन्द्र व्याकरणस्य धातुपाठः अस्ति। शाकटायन व्याकरणस्य धातुपाठः अस्ति। पुनरेकवारं वदामि, अत्र उपरि निर्दिष्टाः सर्वेऽपि धातुपाठाः पाणिनीयव्याकरणस्य धातुपाठाः सन्ति। इत्युक्ते पाणिनीयव्याकरणे पाणिनिना यथा धातवः विरचिताः, तेन क्रमेण एव एतेषु अपि ग्रन्थेषु धातवः विरचिताः सन्ति, परन्तु तत्र पाठभेदाः दृश्यन्ते। एकस्मिन् ग्रन्थे एकः धातुः अस्ति, अपरस्मिन् ग्रन्थे तस्य किञ्चित् परिवर्तनं कृत्वा धातुः अस्ति, नो चेत् सः धातुः त्यक्तः, नो चेत् नूतनः धातुः स्थापितः। अनेन प्रकारेण you can say 90-95% of them are same, but there will be significant differences. तत्र द्वितीये स्थले ये धातुपाठाः अत्र अधः निर्दिष्टाः सन्ति, ते तु भिन्नानां व्याकरणानां धातुपाठाः सन्ति। यथा पाणिनेः एकं व्याकरणं, तथैव चान्द्रव्याकरणम् इति अपरं संस्कृतस्य व्याकरणं वर्तते। जैनेन्द्रव्याकरणं वर्तते। शाकटायनव्याकरणं वर्तते। एतेषां सर्वेषाम् अपि व्याकरणानाम् एते सर्वे धातुपाठाः सन्ति। तत्र भवतां पुस्तके एतत् सर्वं विवरणं दत्वा एकः प्रश्नः अपि कृतः अस्ति। एतेषु सर्वेषु धातुपाठेषु उचितः धातुपाठः कः, मुख्यः धातुपाठः कः, तथा च गौणः, अनुचितः, त्यक्तव्यः इति धातुपाठः कः इति प्रश्नः क्रियते चेत् एतादृशः प्रश्नः नैव करणीयः इति तत्र उत्तरम्। एतेषु कः उचितः ग्रन्थः, कः अनुचितः ग्रन्थः इति प्रश्नः सर्वथा अनुचितः, अप्रशस्तः अस्ति। किमर्थमिति चेत् एतेषां धातुपाठानां निर्माणं भाषायां विद्यमानानां प्रयोगाणां साधुत्वार्थं कृतम् अस्ति। भाषायां प्रयोगः विद्यते, यथा आडम्बरः इति कश्चन प्रयोगः अस्ति। ड्रम् इति अस्य शब्दस्य अर्थः। विडम्बनं, मोकरी इति अस्य अर्थः। एतादृशाः शब्दाः पाणिनीयव्याकरणेन नैव सिद्ध्यन्ति। एतेषु शब्देषु विद्यमानः डम्ब इति धातुः पाणिनीयव्याकरणे न विद्यते, परन्तु चान्द्रधातुपाठे विद्यते। इत्युक्ते भिन्नानां व्याकरणानाम् आधारेण कृताः भिन्नाः धातुपाठाः अस्माभिः यथा योग्यं प्रयोगसाधुत्वार्थं प्रयोक्तव्याः। तत्र 99.99% केसेस् मध्ये पाणिनीय धातुपाठे धातुः अवश्यं भवेत्, परन्तु कुत्रचित् एतादृशानि उदाहरणानि सन्ति। भवतां पुस्तके अपि एतानि उदाहरणानि दत्तानि वर्तन्ते। स्लाइड मध्ये on the top right corner you will see a number which is written over there. This number indicates the chapter number corresponding to this slide.
So for each slide there will be a chapter number. तस्मिन् लेखे यः कोऽपि विषयः आचार्यैः पाठितः अस्ति तस्य विषयस्य तस्मिन् करपत्रे अस्माभिः अध्ययनं करिष्यते। तदनन्तरं वर्गादनन्तरं भवद्भिः तस्य लेखस्य स्वाध्यायरूपेण अध्ययनं करणीयम् इति अत्र अपेक्षा अस्ति। अतः अत्र भाषापाकः द्वितीयः इति पुस्तकस्य 1सप्तत्याधिकशततमः लेखः प्रस्तूयते। तत्र अस्मिन् लेखे यथा अत्र शीर्षकं निर्दिष्टम् अस्ति, धातूनाम् अनेकार्थतायाः विषये बहवः सिद्धान्ताः प्रोक्ताः सन्ति। कः अर्थः? धातुपाठं पश्यामश्चेत् तत्र भू इत्यत्र सत्तायां टु एक्सिस्ट् इति अर्थः दत्तः अस्ति। एध वृद्धौ टु ग्रो इति अर्थः दत्तः अस्ति। अनेन प्रकारेण बहूनां धातूनाम् एकः अर्थः, बहूनां धातूनाम् अर्थद्वयं, कुत्रचित् त्रयः अर्थाः, कुत्रचित् पञ्च अर्थाः इति न्यूनाः अर्थाः एव धातुपाठे दत्ताः सन्ति। परन्तु वस्तुतः धातूनाम् अनेके अर्थाः सन्ति। धातुपाठे पाठितान् अर्थान् विहाय अन्ये अपि अर्थाः धातूनां भाषायाम् अवश्यं विद्यन्ते इति सिद्धान्तं ज्ञापयितुम्, इति सिद्धान्तं स्पष्टीकर्तुं भिन्नाः प्रौढग्रन्थेभ्यः उद्धृताः विषयाः, वचनानि, वाक्यानि अत्र अस्मिन् लेखे दत्तानि सन्ति। So in the chapter 171, all that is given is references from various Praudha Granthas, references from various books that say the same thing again and again and again. धातूनाम् अनेके अर्थाः विद्यन्ते इति। तत्र प्रथमः बिन्दुः माधवीयधातुवृत्तौ इदं वाक्यं विद्यते। उपलक्षणम् अर्थनिर्देशः, अर्थनिर्देशस्य उपलक्षणत्वम् इति। उपलक्षणम् इत्युक्ते रिप्रेजेंटेटिव, इंडिकेटर। धातुपाठे विद्यमानः अर्थनिर्देशः केवलम् इंडिकेटर इति स्वरूपेण एव स्वीकर्तव्यः इति अस्य वाक्यस्य अर्थः। इत्युक्ते तम् अर्थं विहाय अन्ये अपि बहवः अर्थाः एतेषां धातूनां भवितुम् अर्हन्ति इति आशयः। कृदन्तरूपमालायाम् अस्मिन् सन्दर्भे उच्यते धातूनाम् अनेकार्थत्वात् प्रामाणिकाः उचिताः अन्ये अपि अर्थाः ज्ञेयाः। बृहद्धातुरूपावल्याम् उच्यते धातुपाठे क्वचित् अर्थनिर्देशः उपलक्षणं, तदेव वाक्यमस्ति। धातुपाठे क्वचित् अर्थनिर्देशः उपलक्षणम्। तत्र भाष्यकारेण पाणिनीयसूत्रपाठस्य भाष्ये अपि अस्मिन् विषये किञ्चित् चिन्तनं कृतम् अस्ति। तत्र तृतीयाध्यायस्य प्रथमपादे विद्यमानमिदं सूत्रम् अग्नौ परिचाय्योपचाय्यसमूह्याः। अस्य सूत्रस्य अर्थज्ञानं तु इदानीं नापेक्ष्यते, परन्तु तस्मिन् सूत्रे भाष्यकारेण पतञ्जलिना किमुक्तमस्ति तद् इदानीम् अस्माभिः द्रष्टव्यम्। तत्र भाष्यकारः किं वदति? ऊह इति धातुं स्वीकरोति। वस्तुतः ऊह इति धातुः वितर्कः इत्यस्मिन् अर्थे विद्यते। ऊह वितर्के, थर्ड एंट्री ऑन द स्क्रीन, ऊह वितर्के। तस्मात् उपरि अस्ति वह प्रापणे इति भिन्नौ अर्थौ स्तः।
तथापि तस्मिन् सूत्रे भाष्यकारेण किमुच्यते? ऊह इति धातुः अपि वह इत्यस्मिन् अर्थे वर्तते। ऊहिः अपि वह्यर्थे वर्तते। कथं पुनः अन्यः नाम अन्यस्य अर्थे वर्तते? How can one dhatu have the same meaning as another? कथम ऊहिः वह्यर्थे वर्तते? ऊह धातोः एकः अर्थः अस्ति, तस्य वितर्के इति अर्थः तु स्पष्टः। तर्हि ऊह धातोः पुनरेकवारं प्रापणे इति अर्थः कथं भवति इति प्रश्नः अत्र भाष्यकारेण कृतः अस्ति। तथा च तस्य उत्तरं तेन अग्रे दीयते, बह्वर्थाः अपि धातवः भवन्ति। So that's all that is there in this chapter. भिन्नेभ्यः ग्रन्थेभ्यः उद्धृतानि वचनानि एव अत्र अस्मिन् लेखे सन्ति। तेषामेव अध्ययनम् अस्माभिः क्रमेण करिष्यते। तत्र पाणिनीयसूत्रपाठे सेधतेर्गतौ इति एकं सूत्रं वर्तते। सेधतेर्गतौ इत्यत्र गति इति शब्दः निर्दिष्टः अस्ति। तत्र धातुपाठे सिध इति धातुं पश्यामश्चेत् त्रयः धातवः धातुपाठे सन्ति। शिधगत्याम् इति अस्ति, शिध शास्त्रे माङ्गल्ये च इति अस्ति, सिध सम्राद्धौ इति अस्ति। एते त्रयः धातवः सन्ति। एतेभ्यः केवलं गतिः इत्यस्मिन् अर्थे यः सिध धातुः प्रयुज्यते, तस्य कृते एव इदं सूत्रम् अस्ति इति स्पष्टीकर्तुं पाणिनिना सेधतेर्गतौ इत्यस्मिन् सूत्रे गतौ इति निर्देशः कृतः वर्तते। अतः अस्मिन् सूत्रे गति इति शब्दस्य ग्रहणं धातूनाम् अनेकार्थत्वे लिङ्गम् अनेकार्थत्वे ज्ञापकम् अस्ति इति उच्यते। अन्यद् अपि एकम् उदाहरणम् अत्र ग्रन्थे उक्तमस्ति। गुर्द इति धातुं धातुपाठे पश्यामश्चेत् तत्र कः अर्थः निर्दिष्टः अस्ति? गुर्द, गूर्द दीर्घः भवेत् तत्र। तत्र कः अर्थः निर्दिष्टः अस्ति इति चेत् गूर्द क्रीडायाम् एव इति अर्थः निर्दिष्टः अस्ति। किमर्थं धातुपाठे एव इति शब्दः पाणिनिना स्वयं नो चेत् भीमसेन इत्यनेन प्रयुक्तः अस्ति इति चेत् अन्ये धातवः तत्र तत्र विद्यमानान् अर्थान् विहाय अन्येषु अर्थेषु अपि प्रयोक्तुं शक्यन्ते, परन्तु गूर्धधातुः अस्मिन्नेव अर्थे क्रीडायाम् इत्येव अर्थे प्रयोक्तव्यः इति अत्र सः ज्ञापयति। अतः गूर्धक्रीडायामेव इत्यत्र एव इति शब्दस्य ग्रहणमेव धातूनाम् अनेकार्थत्वे लिङ्गम्। एव शब्दस्य ग्रहणमेव धातूनाम् अनेके अर्थाः सन्ति इत्यस्य ज्ञापकरूपेण स्वीक्रियते। तत्र अग्रे गच्छामः। सिद्धान्तकौमुद्यां तृतीयाध्यायस्य तृतीयपादे सङ्घोद्गौ गणप्रशंसयोः इत्यस्मिन् सूत्रे भट्टोजीदीक्षितेन उच्यते, गत्यर्थानां बुद्ध्यर्थत्वात् हन्ति ज्ञाने। वेरी ब्यूटिफुल सिद्धान्त। अत्र भट्टोजीदीक्षितेन किमुक्तमस्ति इति चेत् गत्यर्थकाः प्रायेण सर्वे अपि धातवः कुत्रचित् ज्ञानम् इत्यस्मिन् अर्थे अपि प्रयुक्ताः दृश्यन्ते। सरलम् उदाहरणं, गम इति गत्यर्थकः धातुः अस्ति, तत्र अव इति उपसर्गं योजयामश्चेत् अवगच्छति इत्युक्ते जानाति। अतः सः धातुः बुद्ध्यर्थे अपि प्रयोक्तुं शक्यते,
प्रयुक्तः दृश्यते। अतः अनेन प्रकारेण गत्यर्थकानां धातूनां बुद्धिः, ज्ञानम्, अवगमनम् इत्येते भिन्नाः अर्थाः अपि भवितुम् अर्हन्ति। तत्र अग्रे कृदन्तरूपमालायाम् अस्मिन्नेव सन्दर्भे उपसर्गाणां विषये उपसर्गेण धात्वर्थो बलादन्यत्र नीयते इति उक्त्वा धातूनां नानार्थत्वं स्पष्टीकृतम् अस्ति। धातवः उपसर्गाश्च निपाताश्चेति ते त्रयः अनेकार्थाः स्मृताः प्राज्ञैः पाठस्तेषां निदर्शनम् इति किञ्चित् शिष्टवचनं विद्यते। Shishtavachanam means just a scholarly statement which is not coming from a specific book. So iti Shishtavachanam vidyate dhatavaha upasargascha nipataha iti trayaha इत्युक्ते धातवः उपसर्गाः तथा च निपाताः अव्ययानि तेषां यः अर्थः धातुपाठे नो चेत् कोशे विद्यते तान् अर्थान् विहाय अन्येषु अर्थेषु अपि भवितुम् अर्हन्ति इति अस्य शिष्टवचनस्य आशयः। अन्यदपि एकं शिष्टवचनम् अत्र भवतां पुस्तके दत्तमस्ति। क्रियावाचित्वम् आख्यातुं प्रसिद्धोऽर्थः प्रदर्शितः प्रयोगतः अन्ये मन्तव्याः अनेकार्था हि धातवः इत्युक्ते धातूनां क्रियावाचित्वम् अयं क्रियादर्शकः धातुः अस्ति इति निर्देशार्थं धातुपाठे केवलम् एकः एव मुख्यः प्रसिद्धः अर्थः दर्शितः अस्ति। अन्ये अर्थाः प्रयोगात् ज्ञेयाः धातवः अनेकार्थाः सन्ति इति अत्र आशयः। अन्तिमं वाक्यं क्षीरतरङ्गिणी इत्यस्मात् ग्रन्थात् स्वीकृतमस्ति। बहु सुन्दरः श्लोकः। इत्यादि प्रतिधातुस्थं कियत् व्याचक्ष्महे वयम्। क्षीरतरङ्गिणी इति धातुपाठः अस्ति, पूर्वम् अस्माभिः दृष्टम्। तत्र बहूनां धातूनां निर्देशं कृत्वा अन्ते सः एतद् वाक्यं वदति, he gives up इत्यादि प्रतिधातुस्थं कियद् व्याचक्ष्महे वयं, what things can I tell about these dhatus is just endless. लोकात् सूरिभिः अपि ऊहम्। सूरि पण्डितः, संस्कृतव्याकरणस्य महान् पण्डितः अस्ति चेदपि सर्वेषां धातूनां सर्वाः अर्थाः तेन नैव ज्ञातुं शक्यन्ते। अतः लोकात् इत्युक्ते प्रयोगात् पण्डितैः अपि कः धातुः भवेत्, कः प्रत्ययः भवेत् इति किञ्चित् चिन्तनं करणीयम्। यथा विडम्बन नो चेत् आडम्बर इति शब्दः पूर्वम् अस्माभिः दृष्टः। अस्य शब्दस्य सिद्ध्यर्थं कः धातुः भवेत्, कः प्रत्ययः भवेत्, एतादृशानां प्रश्नानां पण्डितैः अपि चिन्तनं करणीयम्। केवलं मम धातुपाठे धातुः नास्ति अतः इदम् अनुचितं रूपम् इति न वक्तुं शक्यते। अतः लक्ष्यमूलं हि लक्षणम्। लक्ष्य इत्युक्ते अन्तिमः शब्दः, लक्षणम् इत्युक्ते सूत्राणि नो चेत् प्रक्रिया नो चेत् सिद्धिः। अतः लक्ष्यं दृष्ट्वा तस्य लक्षणं, तस्य डेरिवेशन्, तस्य प्रक्रिया पण्डितैः ज्ञेया। इत्येतानि सर्वाणि वाक्यानि युष्माकं 171 एकसप्तत्यधिकशततमे पाठे आचार्यैः सङ्कलितानि सन्ति। तेषाम् इदानीं मया यथामति यथाशक्ति स्पष्टीकरणं कृतम्। भाषापाकः द्वितीयः,
इत्यस्मिन् पुस्तके विद्यमानः 270-शततमः पाठः। धातूनाम् अनेकार्थता। तत्र प्रारम्भे शब्दापशब्दविवेकः इत्यस्मात् ग्रन्थात् एकं वाक्यम् उद्धृतम् अस्ति। सरलमेव वाक्यम्। न हि सर्वः धातुः अनेकार्थः न च एकः सर्वार्थः। सो सर्वः धातुः अनेकार्थः नास्ति, एकः धातुः सर्वार्थः नास्ति। कश्चिद् एव निर्दिष्टार्थम् अतिरिच्य प्रवृत्तः दृष्टः। निर्दिष्टार्थम् धातुपाठे यः अर्थः निर्दिष्टः अस्ति तम् अर्थं विहाय तम् अर्थम् अतिरिच्य अन्यस्मिन् अर्थे प्रयुक्ताः धातवः के के इति पृच्छामश्चेत् कश्चिदेव, a small number. So this is actually turning the coin and trying to say something completely opposite the previous session. The previous lesson said धातूनाम् अनेकार्थाः सन्ति. अत्र किमुच्यते? धातूनाम् अनेकार्थाः अवश्यं सन्ति, परन्तु तादृशाः सर्वे धातवः न सन्ति, केचन एव धातवः सन्ति। अल्पियांसः, लेस् नंबर, अल्पियांसः, अल्पाः अनेकार्थतायाः प्रदेशाः इति चारुदेवशास्त्रिणा शब्दापशब्दविवेकः इत्यस्मिन् ग्रन्थे उक्तमस्ति। तस्मिन्नेव ग्रन्थे तैः अग्रे स्पष्टीक्रियते। अनेकार्थाः धातवः इति वैयाकरणाः प्रतिपन्नाः। धातुपारायणेषु अर्थनिर्देशः प्रकारपरतया कृतः, न अर्थपरिगणनाय। धातुपाठे यः धातूनाम् अर्थः निर्दिष्टः अस्ति, यत्र अनेके अर्थाः निर्दिष्टाः सन्ति, तत्र केवलं प्रकाररूपेण तेषाम् उपस्थापनं कृतमस्ति, परिगणनं नास्ति। कः अर्थः? एते एव अर्थाः, अन्यः एकः अपि नूतनः अर्थः न भवेत् इति नास्ति, केवलं प्रकारपरतया एव अर्थनिर्देशः कृतः अस्ति। अग्रे बहु उत्तमम् उदाहरणम् आचार्यैः शब्दापशब्दविवेकः इत्यस्मिन् ग्रन्थे दीयते। अव इति धातुं पश्यामः। अव इति प्रथमगणस्य भ्वादिगणस्य धातुः अस्ति। अत्र स्क्रीन् मध्ये किञ्चित् ज़ूम् इन् करोमि। तत्र अर्थः दृश्यते चेत् पश्यामः। अव रक्षणगतिकान्ति प्रीति तृप्ति अवगम प्रवेश श्रवण स्वामी अर्थ याचन क्रिया इच्छा दीप्ति अवाप्ति आलिंगन हिंसा दान भाग वृद्धिषु 19 अर्थाः अत्र दत्ताः सन्ति। There are 19 meanings for this धातु। अत्र अस्य धातोः एकः मुख्यः अर्थः, गौणानि अर्थान्तराणि इति न वक्तव्यम्। तत्र 19 अर्थाः सन्ति चेत् प्रथमः मुख्यः, अन्ये गौणाः इत्युक्ते मुख्याः न सन्ति इति न कदाचित् वक्तव्यम्। अवतेः 19 अर्थेषु गुणप्रधानभावकल्पना। गुणप्रधानभावकल्पना इत्युक्ते अयं मुख्यः, अयं द्वितीयः, अयं तृतीयः, एतादृशं भेदप्रकल्पनं न करणीयं। केन न करणीयं? शास्त्रिपारिणेन अपि विदुषा न करणीयं। विदुषा पण्डितः, विद्वान्। कीदृशः विद्वान्? शास्त्रिपारिणः, the one who has crossed the river of knowledge of all the shastras. सर्वेषां शास्त्राणाम् अध्ययनं कृत्वा पारं तत्र अन्यस्मिन् पारे गतः, the one who has completely assimilated all the shastras. Such a scholarly person should also not think like this. किं? तत्र प्रथमः मुख्यः अर्थः, अन्ये गौणाः, एतादृशं परिकल्पनं न हि करणीयम् इति अत्र आचार्यैः प्रतिपादितम् अस्ति। तदेव न, अपि तु तत्र कश्चन अन्यः विषयः अपि अस्ति।
तत्र धातुपाठं पश्यामश्चेत् गतौ इति एकमेव अर्थम् अहं लिखामि। टु गो इत्यस्मिन् अर्थे दृश्यताम् अर्ध से क्रूस् ले क्रूस् रकि कति धातवः धातुपाठे केवलं गतौ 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 इत्यस्मिन् अर्थे सन्ति। प्रायेण 250 एंट्रीज धातुपाठे केवलं गतौ इत्यस्मिन् अर्थे वर्तन्ते। एते सर्वेपि धातवः केवलं गच्छति गच्छति इत्यस्य स्थाने प्रयोक्तव्याः वा? So I know a few people who randomly look at the dhatu patha and Ramaha Gramam Gachati ityasya sthane Ramaha Gramam, they will pick a random verb over here and start putting it. Ramaha Gramam Sarati, Ramaha Gramam Patati, whatever, because all these dhatus have gatau as a meaning. So tatra agre kim spashti kriyate सामान्येन अर्थनिर्देशे कृते अपि धातवः विशिष्टेषु अर्थेषु प्रयुज्यन्ते. So even though these 250 dhatus have the same meaning gatau gatau gatau, tatra pratyekam dhatoho विशिष्टः सूक्ष्मः अर्थभेदः वर्तते. यथा अट्ट इति अस्ति टू वांडर इति अर्थः, सृप इति अस्ति टू क्रौल इति अर्थः, गम इति अस्ति टू गो इति अर्थः, पत इति अस्ति टू फॉल इति अर्थः. अनेन प्रकारेण एते सर्वेपि धातवः यद्यपि गतौ इत्यस्मिन् अर्थे उक्ताः सन्ति, तथापि प्रत्येकं धातोः अर्थः पृथगेव. अतः एते सर्वे पर्यायवाचकाः धातवः, न एकस्य स्थाने अपरः धातुः न प्रयोक्तव्यः इति अपि भवतां पुस्तके स्पष्टीकृतमस्ति. अस्मिन्नेव सन्दर्भे अग्रे न्यास इत्यस्मिन् व्याख्याने, न्यास इज अ कमेंट्री ऑन काशिका. सो न्यास इत्यस्मिन् व्याख्याने विद्यमाना एका पंक्ति भवतां पुस्तके निर्दिष्टा अस्ति. सत्यपि शब्दार्थत्वे भिद्यते एषाम् अभिधेयम्. अभिधेयम् इत्युक्ते सूक्ष्मः अर्थः, तेषां प्रयोगः भिन्नः एव ज्ञेयः. शब्दार्थत्वे तत्र धातुपाठे निर्दिष्टः अर्थः एकः एव अस्ति, तथापि एषाम् अभिधेयं भिन्नम्, एषां सूक्ष्मः अर्थः भिन्नः. यथा कूङ् धातुपाठम् अत्र पश्यामः. कूङ् इति तत्र द्वौ धातु स्तः. कूङ् शब्दे इति भ्वादिगणस्य धातुः अस्ति, कवते इति रूपं भवति. कूङ् तुदादिगणस्यपि शब्द धातुः अस्ति, कुवते इति रूपं भवति. अत्र प्रथमगणस्य कूङ् धातुः तथा च षष्ठगणस्य कूङ् धातुः, एतयोः यद्यपि शब्दे इति अर्थः दत्तः अस्ति, तथापि अयम् अर्थः समानः नास्ति इति तत्र न्यासे स्पष्टीक्रियते. कवतिः प्रथमगणस्य यः कू धातुः अव्यक्ते शब्दे वर्तते. Go to the dhatu patha, see the English meaning over here. To speak inarticulately, अस्पष्ट बोलना. So कूंग शब्दे इति प्रथमगणस्य धातुः अव्यक्ते शब्दे वर्तते. ऊष्ट्रः कोकूयते इति उदाहरणम्. कुवती इत्युक्ते षष्ठगणस्य धातुः आर्तस्वरे वर्तते, टु चिर्प् इति अर्थः. अत्र पश्यामः षष्ठगणस्य कूङ् इति धातुः टु स्पीक् लौड्ली, टु शौट् इत्यस्मिन् अर्थे अस्ति. अयं चोकूयते वृषलः, आर्तस्वरेण ध्वनिं करोति इत्यस्मिन् अर्थे प्रयुज्यते. तत्र तृतीयः अपि एकः कु इत्येव धातुः अस्ति. लुक् एट् दिस् सेकेंड एंट्री. कु इत्येव धातुः अस्ति, सः अपि शब्दे अस्ति. सः तु सामान्य रूपेण शब्दे इत्यस्मिन् अर्थे, टु मेक् नॉइज इत्यस्मिन् अर्थे प्रयुज्यते. कौतीस्तु शब्दमात्रे. अतः त्रयः एकसदृशाः एव धातवः भिन्ने भिन्ने अर्थे प्रयुज्यन्ते इति अत्र निर्णयः. So essentially, chapter number 171 and 172
एतयोः अध्याययोः किमुक्तमस्ति इति एकवाक्येन वदामश्चेत् धातूनाम् अनेके अर्थाः सन्ति। कस्य धातोः के अर्थाः उचिताः इति तु शिष्टप्रयोगाद् एव ज्ञातव्यम् इति अत्र आशयः। अत्र भवतां पुस्तके विद्यमानः 270-अधिकशततमः पाठः समाप्तः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 85-अधिकः शततमः पाठः धातूनां गणानां सम्बन्धीनि मतान्तराणि अस्मिन् पाठे प्रदर्शितानि सन्ति। सामान्यरूपेण धातूनां दशगणाः विद्यन्ते। भ्वादिगणः, अदादिगणः इत्येते सर्वे अस्माभिः ज्ञायन्ते। एतेषां गणानां विषये अपि पण्डितानां मतानि भिद्यन्ते इति अस्मिन् लेखे आचार्यैः स्पष्टीकृतमस्ति। तत्र प्रारम्भे उच्यते भ्वादिगणः, दिवादिगणः चतुर्थः, चुरादिगणः दशमः. These names should be memorized by the way. Bhwadihi, Adadihi, Juhotyadihi, Divadihi, Swadihi, Tudadihi, Rudhadihi, Tanadihi, Kriyadihi, Churadihi. तत्र भ्वादिगणः, दिवादिगणः, चुरादिगणः एते गणाः आकृतिगणाः सन्ति इति केचन पण्डिताः मन्यन्ते। किं नाम आकृतिगणः इति चेत् एतेषु गणेषु धातुपाठे ये धातवः दृश्यन्ते तान् विहाय अन्येऽपि धातवः एतेषु गणेषु भवितुम् अर्हन्ति इति आशयः. It is like an open set. Most of the entries are present, but there will be some new entries that you never knew existed. So अयं गणः इत्युक्ते तत्र भ्वादिगणे प्रायेण सहस्रं धातवः सन्ति भवतां पुस्तके नो चेत् अस्माकं जालपुटे, तथापि तान् विहाय अन्ये केचन धातवः तत्र भवितुम् अर्हन्ति इति आशयः. भ्वादिगणः, दिवादिगणः, चुरादिगणः आकृतिगणः अस्ति इति उच्यते। तत्र सिद्धान्तकौमुद्यां दिवादिगणस्य अन्ते अयं निर्देशः कृतः अस्ति दिवादिस्तु भ्वादिवद् आकृतिगणः। एकस्मिन्नेव वाक्ये द्वयोः गणयोः आकृतिगणत्वं तेन ज्ञापितम्। भ्वादिवत् दिवादिः आकृतिगणः तेन क्षीयते, मृग्यति इत्यादि सिद्धिः आहुः। सो क्षी धातु, मृग धातु एते धातवः चतुर्थे गणे दिवादिगणे धातुपाठे न सन्ति। तथापि मृगधातोः चतुर्थगणसदृशानि शन् प्रत्ययान्तरूपाणि दृश्यन्ते। मृग्यति इति प्रसिद्धः प्रयोगः अस्ति। एतादृशाः प्रयोगाः कथं साधुत्वं प्राप्नुवन्ति इति चेत् एते धातवः दिवादिगणे एव सन्ति इति मन्तव्यम्। परन्तु अस्माकं धातुपाठे तु न सन्ति इति चेत् अयं धातुपाठः, अयं दिवादिगणः आकृतिगणः अस्ति इति उत्तरम्। सिद्धान्तकौमुद्यां चुरादिगणस्य अन्ते at the end of the entire धातुपाठ अस्मिन्नेव सन्दर्भे बहु सुन्दराणि वाक्यानि विरचितानि निर्दिष्टानि सन्ति। एवं, so he lists the entire Churadigana and then he says evam, like this. Pre andolayati, prenkholayati, vidambayati, adhirayati. A bunch of dhatus will be there. Anye api dhatavaha bhavanti. Yesham nirdeshah asmabhihi न कृतः इति. अतः चुरादिगणः अपि आकृतिगणः आन्दोलयति, प्रेङ्खोलयति, विडम्बयति, अधीरयति इत्यादयः सर्वे धातवः तत्र सन्ति। अन्ये तु इत्युक्ते अन्ये वैयाकरणाः दशगणिपाठः बहुलम् इत्याहुः।
केचन वैयाकरणाः किं मन्यन्ते इति चेत् सर्वे दशगणाः एवाकृतिगणाः सन्ति, प्रत्येकं गणे कुत्रचित् नूतनः धातुः भवितुम् अर्हति इति केचन वैयाकरणाः मन्यन्ते। तेन अपठिताः अपि सौत्रलौकिकवैदिकाः बोध्याः। अतः अस्मिन् धातुपाठे ये केऽपि धातवः न पाठिताः सन्ति, सौत्राः सन्ति इत्युक्ते सूत्रपाठे दृश्यन्ते, स्तम्भु एतादृशाः, नो चेत् वेदेषु दृश्यन्ते, नो चेत् लोकानां व्यवहारे दृश्यन्ते लौकिकाः, ते सर्वेऽपि धातवः यथा योग्यं तस्मिन् तस्मिन् गणे सन्ति एव इति निर्णयः करणीयः। अपरे तु नवगणिपाठः बहुलम् इत्याहुः। केचन अन्ये जनाः किं वदन्ति, नवगणिपाठः, आदिस्थाः नवगणाः अपि आकृतिगणाः इत्येव स्वीकर्तव्यम्। तेन अपठितेभ्यः अपि क्वचित् स्वार्थेणिच् भवति। ये धातवः दशमगणे न सन्ति तेभ्यः अपि कुत्रचित् स्वार्थेणिच् प्रत्ययः भवेत्। प्रायेण णिच् प्रत्ययः कदा भवति, प्रयोजकः अर्थः क्रियते। रामः पठति, रामः पाठयति, टीचर्स। प्रयोजकः अर्थः अस्ति चेत् णिच् प्रत्ययः भवति। परन्तु कुत्रचित् बहुभ्यः धातुभ्यः स्वार्थे अपि णिच् प्रत्ययः अवश्यं भवितुम् अर्हन्ति इति अत्र अस्य वाक्यस्य आशयः अस्ति। अस्मिन् सन्दर्भे एकं वाक्यं दीयते, रामः राज्यम् अचीकरत्। अचीकरत् इति शब्दः क्रू धातोः णिजन्तस्य लुङ्लकारस्य रूपम् अस्ति। क्रू धातोः णिच् प्रत्ययः कृतः अस्ति, परन्तु तत्र कारयति इति अर्थः न विद्यते, अपि तु केवलं करोति इत्येव अर्थः तत्र विद्यते। इत्युक्ते रामः राज्यं कृतवान् इत्येतम् एव अर्थं ज्ञापयितुं रामः राज्यम् अचीकरत् इति णिजन्तस्य प्रयोगः क्रियते। चुरादिभ्यः एव बहुलं णिज् इति अन्ये। केचन अन्ये वदन्ति चुरादिगणस्य धातुभ्यः कुत्रचित् णिच् प्रत्ययः भवेत्, कुत्रचित् णिच् प्रत्ययः न भवेत्। अनेन प्रकारेण एते सर्वे अपि पक्षाः प्राच्यां ग्रन्थे स्थिताः। पूर्वं ये वैयाकरणाः आसन् तेषां सर्वेषां ग्रन्थे एते सर्वे पक्षाः निर्दिष्टाः सन्ति, एतेषां विवरणं लभ्यते इति अत्र सिद्धान्तकौमुद्यां चुरादिगणस्य अन्ते निर्दिष्टम् अस्ति। अस्मिन्नेव लेखे अग्रे क्षीरतरङ्गिण्याः एकं श्लोकं निर्दिश्य तस्मिन् सन्दर्भे विवरणं दत्तम् अस्ति। व्हाट अ ब्यूटिफुल श्लोक। व्याख्यातेयं नवगणी कुशकाशावलम्बनात् चुरादीधुनारब्धो यत्र भग्ना महारथाः पाठेऽर्थे चागमभ्रंशान् महतामपि मोहतः न विद्मः किं जहीमोऽत्र किमुपादद्महे वयम्। कः अर्थः? क्षीरतरङ्गिण्यां नवगणाः तेन स्पष्टरूपेण उक्ताः, तस्माद् अनन्तरं चुरादिगणस्य दशमगणस्य परिगणनात् पूर्वं तेन अयं श्लोकः तत्र निर्दिष्टः अस्ति। व्याख्याता इयं नवगणी। नवगणानां व्याख्यानम् इदानीं कृतम्। कथं कृतं? कुशकाशावलम्बनात्। कुशकाशावलम्बन न्यायः इति कश्चन अस्ति, बहुभिः प्रायेण ज्ञायेत। कुशकाशावलम्बनात् अत्र कः अर्थः? with a lot of efforts by hook or crook. So I looked this book, that book, here, there. I consulted so many scholars. Somehow I have
finally made the exhaustive list of the 9 ganas. But now I start the 10th gana. Churadi adhuna arabdhaha yatra bhagna maharathaha. Even the scholars get completely confused. They get broken when it comes to the discussion of Churadi Gana. Atra maharathaha api bhagnaha santi patherte chagama bhramshan. There are so many variations, so many new additions, so many alterations. न विद्मः किं जहीमोऽत्र किं किं त्यजामि किम् उपादद्महे वयं किं किं स्वीकरोमि इति इदानीम् अस्माभिः न ज्ञायते. So he basically throws up his hands and says, I don't know what to do now. नवगणी तु इदानीं व्याख्याता परन्तु दशमगणस्य विषये महारथा अपि भग्नाः सन्ति न विद्मः न जानीमः किम् अत्र जहीमः कस्य त्यागं कुर्मः किम् उपादद्महे वयं किं वयम् अग्रे वदामः इति क्षीरतरङ्गिण्यां चुरादिगणस्य आदौ निर्देशः कृतः अस्ति. एते सर्वेऽपि सन्दर्भाः भवतां 185th पञ्चाशीत्युत्तरशततमे पाठ्ये विद्यन्ते. अनेन सह अस्य पाठस्य अपि अध्ययनं समाप्तम्.